విద్యా జ్ఞానం సాధనలో సిద్ధి కావాలంటే శ్రీ నారద స్తోత్రాన్ని పఠించండి శ్రీ నారద స్తోత్రం శృతచారిత్యోర్జాతో శ్రీనారదస్తోత్రం శ్రుతచారిత్రయోర్జా అగుప్త శృతచారిత్రం నారదం తం నమామ్యహం అరతిక్రోధ చాపల్యే భయం చ అధీర్ఘ సూత్రం ధీరం చ నారదం తం నమామ్యహం कामाद्वा यदि वा लोभा द्वाचं यो नन्यधापदेद् उपास्यं सर्वजन्तूनां नारदं तं नमाम्यहम् आध्यात्मगतितत्त्वज्ञं क्षान्तं शक्तं जितेन्द्रियं ऋजुं यदार्धवक्तारं नारदं तं नमाम्यहं तेजसा यशसा बुद्ध्या नयेन विनयेन च जन्मना तपसा वृद्धं नारदं तं नमाम्यहम् सुखशीलं सुखं वेशं सुभोजं स्वाचरं शुभं सुचक्षुषं सुवाक्यं च नारदं तं नमाम्यहं कल्याणं कुरुते गाढं पापं यस्य न विद्यते न प्रीयते परानर्थे योऽसौ तं नौमि नारदं वेदस्मृतिपुराणोक्ता धर्मे यो नित्यमास्थितः प्रियाप्रियविमुक्तं तं नारदं प्रणमाम्यहम् अशनादिष्वलिप्तं च पण्डितं नालसं द्विजं बहुश्रुतं चित्रकथं नारदं प्रणमाम्यहं नारदे क्रोधे च कामे च भूतपूर्वोऽस्य विभ्रमः नाशिता दोषा नारदं तं नमाम्यहं वीतसम्मोहदोषो यो दृढभक्तिश्च श्रेयसी सुनयं तं च नारदं प्रणमाम्यहम् असक्तः सर्वसंज्ञेषु यस्सक्तात्मेति लक्ष्मते अधीर्घसंशयोवाग्मी नारदं तं नमाम्यहं न त्यजत्यागमं किञ्चिद्व्यस्तपोनोपजीवति अवन्ध्यकालो यस्यात्मा तमहं नौमि नारदं कृतश्रमं कृतप्रज्ञं न च तृप्तं समाधितः नित्यं यत्नात् प्रमत्तं च नारदं तं नमाम्यहं न हृष्यत्यर्धलाभेन यो लोभेन व्यदत्यपि स्थिरबुद्धिरसत्तात्मा तमहं नौमि नारदं तं सर्वगुणसम्पन्नं दक्षं शुचिमकारतं कालज्ञं च नयज्ञं च शरणं यामि नारदं फलश्रुति इमं स्तवं नारदस्य नित्यं राजान् पठाम्यहम् तेन मे परमां प्रीतिं करोति मुनिसत्तमः अन्योऽपि यः शुचिर्भूत्वा नित्यमेतां स्तुतिं जपेत् अचिरात्तस्य देवर्षिः प्रसादं कुरुते परं येतान्गुणाना नारदस्य त्वमधा कन्यपार्थिवा जपनित्यं स्तवं पुण्यं प्रीतिस्ते भविता मुनिः ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి అలాగే ఈ వీడియోనైతే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి అండ్ మీరు కూడా తప్పకుండా లైక్ చేయండి